मुनित्रय प्रार्थना। येनाक्षर समाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः समश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओम नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। अस्यां कक्षायां वयं 8 to 68 आरभ्य पठामः। 8 to 68 अहन् इति सूत्रं। पदस्य रुः अनुवर्तते। अहन् इति पदस्य रुर्भवति। अलो अन्त्यस्य इति अन्त्यनकारस्य रुत्वं भवति इत्यर्थः। अहन् इति नकारान्त नपुंसकलिंग शब्दः। It means a day, including daytime and night time, or only daytime. प्रातिपदिकान्तस्य नलोप प्रातिपदिकान्तस्य इति 8 to 7 सूत्रे नकारस्य लोपे प्राप्ते तद् अपवादत्वेन अस्मिन् सूत्रे रुत्वं विधीयते। उदाहरणानि वदामः। अहन् इति यत्र पदत्वं भवति तत्रैव उदाहरणं दातव्यम्। अहन् इति शब्दस्य द्वितीया चतुर्थी पंचमी विभक्तिषु विवचन रूपम्। अत्र किं भवति? स्वादिषु असर्वनामस्थाने इति 1417 सूत्रात् अहन् शब्दस्य पदत्वं भवति। तो अहन् प्लस भ्याम् इति स्थिते तृतीया चतुर्थी पंचमी विभक्तिषु विवचन रूपम्। अहन् इति शब्दस्य पदत्वम् अस्ति इति कृत्वा नकारस्य रुत्वं भवति। अहर् प्लस भ्याम् इति भवति। अत्र रेफात् परे भकारः वर्तते इति असि च अतोरोरप्लुगादप्लुते इति अनुवृत्य असि च इति 6110 सूत्रेण उत्वं भवति। उत्वस्य उत्वं भवति। अह प्लस उ प्लस भ्याम् आद् गुणः अहोभ्याम् इति रूपं भवति। अहन् शब्दस्य द्वितीया बहुवचन रूपम् अहन् प्लस भिस्। अत्रापि अहन् शब्दस्य पदत्वं सिद्ध्यति। अहन् प्लस भिस् इति नकारस्य रुत्वम् अहर् प्लस भिस्। अत्र पुनर् यथा पूर्वं रुत्वस्य उकारः आद् गुणः अहोभिः इति रूपम्। Then we will take up example of a different kind. बहुव्रीहि समासः। दीर्घम् अहः यस्मिन् इत्यर्थे बहुव्रीहि समासः। That means the daytime is longer than the night time ityarthah. In which day the daytime is longer than the night time ityarthe दीर्घ प्लस अहन् दीर्घाहन् इति समासः। अत्र अस्य समासस्य प्रथमैकवचन रूपं दीर्घाहन् प्लस सु। अल्ज्ञादि सूत्रेण सु इत्यस्य लोपः दीर्घाहन्। अत्र ऋत्वस्य प्रकृतसूत्रे विहितस्य ऋत्वस्य सर्वनामस्थाने च असम्बुद्धौ इति सूत्रं
ऋत्वस्य असिद्ध सूत्रं प्रति ऋत्वस्य असिद्धत्वात् नकारस्य उपधायाः दीर्घो भवति। दीर्घाहान् इति दीर्घेण दीर्घाहान् इति रूपं भवति। प्रकृतसूत्रेण नकारस्य ऋत्वं दीर्घाहार इति रूपं भवति। दीर्घाहार निदाघः इति स्थिते दीर्घाहार निदाघः इत्युक्ते the summer season is having longer daytime. एवं स्थिते भो भगो अभो अपूर्वस्य यो असि रोः इति अनुवृत्य 8317 सूत्रेण रेफस्य यकारः भवति। रेफस्य यकारे कृते तस्य अलि सर्वेषां लोपः इति 8322 सूत्रेण लोपो भवति। तेन अंतिमं रूपं दीर्घाः निधाघः इति भवति। अत्र दीर्घाः इति उदाहरणं। The summer season has long daytime इत्यर्थः। Another example we will take. दीर्घाहन् इत्यस्य सम्बुद्धौ दीर्घाहन् प्लस सु अल्ज्ञादि सूत्रेण सु इत्यस्य लोपः। हे दीर्घाहन् प्रकृत सूत्रेण ऋत्वं हे दीर्घाहर् हे दीर्घाहो दीर्घाहर् प्लस अत्र इति स्थिते अतोरोरप्लुदादप्लुते इति 6109 सूत्रेण उत्वं भवति आद् गुणः भवति। एङ्गः पदान्तादति पररूपं भवति। हे दीर्घोः अत्र इति रूपं भवति। ओ द लॉन्ग डे टाइम्ड हॉट सीजन इत्यर्थः। देयर इज वन वार्तिकम हियर। अह्नः रुविधौ रूप रात्रि रथन्तरेषु उपसंख्यानं कर्तव्यम्। अत्र पदस्य ऋत्वं विहितं मुख्य सूत्रेण पाणिनि सूत्रेण वार्तिककारेण अह्नः that means अहन् इति शब्दस्य ऋत्वविधि प्रसंगे अहन् इत्यस्मात् रूप रात्रि रथन्तर इति तेषां समासानम् अपि उपसंख्यानं ऋत्वविधानं कर्तव्यम् इत्यर्थः। रूपम् इति उदाहरणम्। अहन् प्लस रूपं विशेषण समासः। नकारस्य ऋत्वं अहर् प्लस रूपम्। अत्र अतोरोरप्लुदादप्लुते असि च इति सूत्रेण ऋत्वस्य उकारः अह उ रूपम्। आद् गुणः इति गुणसन्धिः। अहो रूपम् इति अन्तिमं रूपम्। अहश्च रात्रिश्च इति रूपमिति उदाहरणं दत्तं किल। रात्रि इति उदाहरणम्। अहश्च रात्रिश्च इति द्वन्द्व समासः। अहन् रात्रि इति समासो भवति। ऋत्वं भवति प्रकृत सूत्रात् वार्तिकाच्च अहर् प्लस रात्रि। अत्र अहः सर्वैकदेश संख्यात पुण्याच्च रात्रेः इति 5487 सूत्रेण अत्र अच्चिति प्रत्ययान्त समासान्त प्रत्ययः। एतेन सूत्रेण अहर् प्लस रात्रि प्लस अच् भवति। अहर् रात्र इति भवति। अहर् रात्र रेफस्य अतोरोरप्लुदादप्लुते इति उत्वं भवति। आद् गुणः भवति। अहोरात्रः इति अन्तिमं रूपं भवति। इट मीन्स द डे एंड नाइट इत्यर्थः। अनदर एग्जांपल रथान्तरम् इति उत्तरपदस्य उदाहरणम्। अह्नः रथन्तरम् रथान्तरम् इति नास्ति। अह्नः रथन्तरम् इति अर्थे षष्ठी समासः। अहन् रथन्तरम् इति समासस्य रूपं प्रकृतवार्तिकेन नकारस्य ऋत्वम् अहर् रथन्तरम्। रेफस्य उत्वं गुणस्य अहो रथन्तरम् इति अन्तिमं रूपं भवति। अत्र रथन्तरम् इति
तस्य अर्थः रथं तरति इति. Ratham means it has got a meaning of body also, not only chariot but body. He exceeds the body. He crosses the body. Ichartha Radhantaraha iti. Atra etat sutram ro asupi iti anantara sutrasya apavadaha rutvam. Atra upasankhyaayate etena vartikena. अपरे आह सामान्येनैव रेफादौ रुत्वं भवति. उदाहरणार्थम् अहं रम्यम्, अहर् रम्यम्, अहु रम्यम्, अहो रम्यम्. द डे इज प्लेजेंट इत्यर्थः. एवं अहो रत्नानि. इट मीन्स केवलं रूप रात्रि रथंतर शब्देषु परे एव न रेफादि शब्दस्य परे च एतेन वार्तिकेन अहं शब्दस्य रुत्वं भवति इति अपरेषां मतः. Now we will go to the next sutram 8 to 69. रो असुपि अहन् इति अनुवर्तते. अहन् शब्दस्य रः असुपि इति सन्धिविभागः. अत्र रुत्वम् इति नास्ति, केवल रेपः. रः इति अकारः उच्चारणार्थः. रेफादेशः भवति इत्यर्थः. असुपि इट मीन्स सुप्रत्ययान्त शब्दः परे न वर्तते यत्र इत्यर्थः. वृत्तिः अहन् इति शब्दस्य रेफादेशो भवति. रुत्वं भवति इति पूर्वमुक्तम्. अत्र रेफादेशो भवति, र इति भवति इति. असुपि परतः सुप्रत्ययान्त शब्दः परे न वर्तते यत्र इति सूत्रस्य अर्थः. उदाहरणं दीयते. We have to take after अहन् शब्द असुप् we have to take. So अह्नि ददाति इत्यर्थे. That means he gives in daytime इत्यर्थः. अत्यंत संयोगे द्वितीया विभक्तिः इति 2129 सूत्रेण अत्र अहन् इति द्वितीयान्त शब्दः. अहन् ददाति. ददाति इति सुप्रत्ययान्त शब्दः न वर्तते इति अहन् शब्दात् परे ददाति शब्दः असुप् वर्तते इति कृत्वा अत्र नकारस्य रेफादेशः. अहर् ददाति. He gives in the daytime इत्यर्थः. एवमेव अह्नि भुङ्क्ते इत्यर्थे. He eats in the daytime इत्यर्थे. अत्रापि अत्यन्त संयोगे द्वितीय अहन् भुङ्क्ते इति रूपं. नकारस्य रेफः अहर् भुक्ते इति रूपं. Now एतत् सूत्रं यथा पूर्वमुक्तम् अहन् इत्यस्य अपवादः. अहन् इति सूत्रं पदसम्बन्धी. अत्र पदसम्बन्धी नास्ति. अहर् ददाति इति अत्र यदि रुत्वं भवति, यदि रुत्वं स्यात् असि च इति 6110 सूत्रेण रुत्वं प्रसज्येत. तस्माद् रेफः विधीयते. अत्रापि प्रत्ययलोपे प्रत्ययलक्षणम् इति 1162 सूत्रेण पूबस्ति इति दोषः न भवति. अह्नः रेफादेश विधौ लुमतालोपे प्रत्ययलक्षणस्य निषेधः. अत्र अयम् अहः शब्दः उपरो न भवति. लोपशब्देन यत्र लुप्यते तत् प्रत्ययलक्षणो भवत्येव. यथा हि दीर्घाः निदाघः. अत्र अल्ज्ञादि सूत्रेण लोपेन प्रत्ययस्य निवृत्तिर्भवति. द नेक्स्ट सूत्रद्वयं 8 to 70 71 छन्दसि एव वर्तेते. तद् न स्वीकुर्मः. 8 to 72
वसु स्रंसु ध्वंसु अनडुहां दः इति सूत्रम्। अत्र पदस्य इति अधिकृतं पूर्वस्मात् सूत्रात् सः इति वर्तते। सः मीन्स् सकारस्य दकारः। सः दः, सः इति प्रथमं षष्ठी विभक्तिः, दः इति प्रथमा विभक्तिः। सकारस्य दकारादेशः भवति इत्यर्थः। कस्य भवति सकारस्य दकारादेशः? वसु स्रंसु ध्वंसु अनडुः एतेषां। वसु मीन्स दिस इज प्रत्यय, सो वसु प्रत्ययान्त शब्दः इति स्वीकरणीयं। प्रत्यय ग्रहणेन तदन्ताः ग्राह्याः इति न्यायेन। सः इत्येषः अनुवर्तते। सः वसुः इत्यस्यैव विशेषः। सकारान्त वसु प्रत्ययान्त शब्दः इति विज्ञायते। कदाचित् वसु प्रत्ययान्त शब्दः कुत्रचित् सकारान्तः न स्यात् इति तत्र एतद् सूत्रं न अन्वेति। यत्र वसु प्रत्ययान्त शब्दः साक्षात् सकारान्तः भवति तत्रैव एतस्य सूत्रस्य अन्वयः। स्रंसु ध्वंसु इति अवस्रंसनार्थे धातु सकारान्तौ एव इति सः इति शब्दः अत्र न अनुवर्तते। अनडुः इति शब्दः अकारान्त शब्दः। अनडुः मीन्स् ऑक्स। तेन अनडुः इति हकारान्त शब्दः, तो असंभवात् अस्मिन् सद्ये अपि सः इति न अनुवर्तते। अकारस्य दकारो भवति इति अनुवर्तते। वृत्तिः एवं लिख्यते। वसु प्रत्ययान्तस्य पदस्य सकारान्तस्य स्रंसु ध्वंसु अनडुः इति एतेषां च दकारादेशो भवति। उदाह्रियते। प्रथमं वस्वन्तस्य शब्दस्य उदाहरणम्। वस्वन्तस्य शब्दस्य विद्वस् इति शब्दः। विदेः चतुर्वसुः 7136 सूत्रेण विदज्ञाने इति धातोः तत्रर्थे वसु प्रत्ययः। एतद् वसु प्रत्ययः उगित्, तत्र उकारः इत् वर्तते इति उगित् मध्ये एतद् अस्ति। विद्वस् इत्युक्ते ज्ञानवान् इत्यर्थः। विद्वस् इति तस्मात् तृतीय चतुर्थी पंचमी विभक्तिषु द्विवचनम् उदाह्रियते। विद्वस् प्लस् व्याम्। अत्र प्रकृतसूत्र अनुसारं सकारस्य दकारादेशः विद्वद्भ्याम् इति रूपं भवति। बै पंडिट्स तृतीया, चतुर्थी फॉर पंडिट्स, पंचमी फ्रॉम पंडिट्स इत्यर्थः। नौ तृतीया बहुवचनं विद्वस् प्लस् भिस्, सकारस्य दकारादेशः विद्वद्भिः। Then another type of vasu pratyaya will take up. Vasuscha chandasi iti 3-107 सूत्रे वसु इति प्रत्ययः। लिटः वसु इति वैदिक प्रयोगे प्रत्ययः। अत्र एतदपि उगितेव। लिटः प्रत्याम्नायो भवति। एतत् एवं भवति प्रक्रिया। पिबतेर्धातोर्वा पा पाने पिबति इति आदेशः, तस्मात् धातोर्वा पा रक्षणे इति धातोर्वा लिट्। लिटः वसु प्रत्ययः। पा प्लस् लिट्। अत्र वसु प्रत्ययः आर्धधातुकम्। आर्धधातुकस्य इडु अलादेः इति सूत्रात् क्रीडागमे क्रीडागम सहितं भवति। पा प्लस् लिट् प्लस् इट् प्लस् वस्। अत्र लिटि द्वित्वं भवति। पा पा
इट् वस् अभ्यासकार्याणि ह्रस्वः इति अभ्यासकार्यं प भवति। धातुः पा पा प्लस इट् प्लस वसु इति स्थिते आतो धातोः इति आकारस्य लोपः। तो पा इति अकारः भवति, आकारस्य लोपे कृते अकारः भवति। प पकारः प्लस इ वस् पिवस् इति भवति। पिवस् इति रूपं भवति वैदिक प्रयोगः अन्तिमं रूपम्। तस्मात् तृतीया चतुर्थी पंचमी विवचने भ्याम् पपिवस् प्लस भ्याम् सकारस्य दकारादेशः पपिवद्भ्याम् इति रूपम्। तृतीया बहुवचने पपिवस् प्लस भिस् पपिवद्भिः इति रूपम्। Now having finished वसु प्रत्ययान्त उदाहरणं, let us take up स्रंस् स्रंस् इति धातुः स्रंसु अवस्रंसने अवस्रंसनं नाम falling down इत्यर्थः। तत्र उखायाः स्रंसते इत्यर्थे क्विप् प्रत्ययः उखास्रंस् क्विप् सर्वलोपि उखास्रंस् इति रूपं भवति। तस्य व्याम् इति प्रत्यये कृते यथा पूर्वं तृतीया चतुर्थी पंचमी द्विवचनम् उखा स्रंस् प्लस भ्याम् इति स्थिते उखास्रंस् इति विबन्त रूपम् इति कृत्वा अत्र अनिदितां हल उपधायाः नीति इति 6424 सूत्रेण उपधायाः नकारस्य लोपो भवति। तेन उखास्रंस् इति अनुस्वारस्य लोपेन उखास्रस् इति रूपं भवति। उखास्रस् प्लस भ्याम् सकारस्य दकारादेशः उखास्रद्भ्याम्। एवञ्च उखास्रंस् प्लस भिस् तृतीया बहुवचनम् उखास्रद्भिः इति। उभयत्रापि अनिदितां हल उपधायाः उपधायाः लोपः भवति। उपधा नकारस्य लोपः भवति। उखास्रंस् इत्युक्ते what is the meaning of this which falls from the frying pan? Ukha means frying pan. Now we will take up Dvamsu ityasya udaharanam स्वीकुर्मः। Dvams इति Dvamsu इत्यस्य अर्थोऽपि अवस्रंसनार्थः falling down। पर्णात् ध्वंसते इत्यर्थे क्विप् प्रत्ययः पर्णध्वंस् इति रूपं भवति। अत्रापि एतद् उगित् इति कृत्वा तत्र पर्णध्वंस् इति अनिदित् इति कृत्वा उपधायाः नकारस्य लोपः क्विप्पपि कित् भवति इति कृत्वा अनिदितां हल उपधायाः निति इति सूत्रेण अत्र नकारस्य लोपः पर्णध्वस् इति रूपं भवति। तस्मात् भ्याम् सकारस्य दकारादेशे पर्णध्वद्भ्याम्। अनन्तरं पर्णध्वंस् प्लस भिस् तृतीया बहुवचनं पर्णध्वद्भिः इति रूपम्। उभयत्रापि उपधा नकारस्य लोपः। पर्णध्वंस् means that which falls down from the leaf इत्यर्थः। Now we will take up the word anaduh शब्दः। अनडुः इति हकारान्त शब्दः आक्स् इत्यर्थः। अनडुः प्लस भ्याम् यथा पूर्वं तृतीया चतुर्थी पंचमी विभक्ति विवचनम् हकारस्य दकारः प्रकृतसूत्रेण अनडुद्भ्याम्। तृतीया बहुवचने अनडुः प्लस भिस् हकारस्य दकारादेशः अनडुद्भिः इति रूपम्। अत्र सकारस्य दकारः सः इति अनुवर्तते। अत्र प्रकारस्यैव भवति।
विद्वस् प्लस सु इति स्थिते अत्र विद्वस् इति पदं न भवति सर्वनामस्थानभावात्। सर्वनामस्थान स्वादिषु असर्वनामस्थाने पदं भवति। एतत् सर्वनामस्थानमिति कृत्वा अत्र विद्वस् शब्दः पदं न भवति। तेन सकारस्य दकारो न भवति अत्र। उगिद तर्हि विद्वस् प्लस सु इति प्रथमाविभक्ति एकवचनरूपं कथं भवेत्? दकारो न भवति एव, किन्तु किं रूपं भवेत् इति पश्यामः। उगिदचां सर्वनामस्थाने अधातोः इति सूत्रेण एतद् वसु इति उगित् प्रत्ययान्त शब्दः इति कृत्वा नुम् आगमः भवति। उगिदचां सर्वनामस्थाने अधातोः 7170 सूत्रेण तो नुमागमः। उगिद अचो अन्त्यात् परः इति अन्त्यस्य अचः परं भवति नुमागमः। तो नुम् मीन्स नकारः। विद्वन् प्लस स भवति। विद्वन् प्लस सु इति प्रथमा विभक्ति प्रत्ययः। अल्ज्ञादि सूत्रेण सुलोपः भवति। विद्वन् प्लस सु। अत्र तान्त महतः संयोगस्य 6-4-10 सूत्रेण अत्र नकार उपधायाः अकारस्य दीर्घः भवति। विद्वान् प्लस सु भवति। संयोगान्तस्य लोपः इति सूत्रेण 8-33 सूत्रेण अन्त्यस्य सकारस्य लोपः भवति। विद्वान् इति विद्वस् शब्दस्य प्रथमा विभक्ति एकवचनरूपं विद्वान् इति। एवमेव वसु प्रत्ययान्तस्य इतरम् उदाहरणं पपिवस् इति पूर्वं स्वीकृतं। पपिवस् प्लस स प्रथमा विभक्ति एकवचनम्। अत्र प्रक्रिया पूर्वते भवति। पपिवान् इति रूपं भवति। अत्र एतयोः उदाहरणयोः नकारस्य दकारादेशः न भवति। किमर्थं? तत्र पदत्वं नास्ति इति। नौ विद्वन् प्लस स इत्यत्र पदस्य सकारान्तस्य ससजुषोरुः इति 66 सूत्रेण ऋत्वं प्राप्येत इति आशंका। संयोगान्तस्य लोपः इति अत्र सकारस्य लोपः कृतः। तस्य एतद् संयोगान्तस्य लोपः इति 33 सूत्रेण लब्धम्। लोपे कर्तव्ये सकारस्य ऋत्वम् इति असिद्धं भवति। एतद् अनन्तरसूत्रमिति ऋत्वविधानसूत्रम् अनन्तरमिति कृत्वा लोपे कर्तव्ये सकारस्य ऋत्वम् असिद्धम्। यत्र ऋत्वम् अप्राप्तं भवति इदम् आरभ्यते इति तद् बाध्यते। ऋत्वं बाध्यते। अत्र संयोगान्तलोपस्तु नैवमिति तेन एतदेव तत्त्वं बाध्येत। नौ अनडुहः अपि ओढः इति 8-31 सूत्रेण धत्वं भवति। धत्वमपि अनेन सूत्रेण बाध्यते। नुमागमस्य तु विधान सामर्थ्यादेव भवति। अत्र अनडुः शब्दस्य प्रथमा विभक्ति रूपं पश्यामः। अनडुः प्लस सु इति स्थिते सौ अनडुहः 7182 सूत्रेण नुमागमः। तो नुमागम अत्र नकारस्य आगमत्वं कुत्र भवति? अनडुः शब्दस्य उकारात् परं भवति। तो अनडु न भवति। अत्र चतुरनुडुहोः आमुदात्तः इति सूत्रं 7198 तेन प्रक्रिया एवं क्रमेण भवति। अनडु आ सु अनडुवाः स नुमागमः। अनडुवान् सु अल्ज्ञादि लोपः सु इत्यस्य लोपः अनडुवान् नकार अत्र अनडुवान् इति हु इति
अत्र संयोगान्तस्य लोपः इति अकारस्य लोपः अनडुवान् इति प्रथम एकवचन रूपम् अनडुवान् मीन्स् ऑक्स सम्बुद्धौ अम्मागमः भवति अम् सम्बुद्धौ इति 7199 सूत्रेण अमागमे कृते ए अनडुवन् इति सम्बुद्धि रूपं भवति एतत् सर्वमपि पदस्य इति अधिकृतम् इति कृत्वा पदस्यैव एवं कार्याणि भवन्ति यत्र पदत्वं नास्ति फॉर एग्जांपल विद्वस् प्लस औ इति प्रथमा विभक्ति द्विवचने अत्र विद्वस् शब्दः तस्य पदत्वं नास्ति विद्वस् प्लस औ इति स्थिते एतं सर्व प्रक्रिया अनन्तरं विद्वांसौ इति रूपं भवति अत्र तौ आम चतुरणोः आम उदात्तः इति सूत्रेण आमागमः भवति विद्वांसौ इति रूपं भवति एवं प्रक्रिया एवं क्रमेण भवति विद्वस् नुमागमः विद्वन्स् आमागमः विद्वांस विद्वांसौ नश्च अपदान्तस्य जलि इति नकारस्य अनुस्वारः विद्वांसौ बहुवचने विद्वत् शब्दस्य प्रथमा विभक्तौ विद्वस् प्लस अस् इति स्थिते नुमागमः विद्वंस आमागमः विद्वांस अस् विद्वांसः नश्च अपदान्तस्य जलि इति नकारस्य अनुस्वारः Now we will go to the next sutram 8 to 73 तिप्यनस्तेः सह दः इति अनुवर्तते पदस्य इति अधिकृतं सकारस्य सकारादेशः भवति इति अनुवर्तते नौ सन्धि विभागं कुर्मः तिपि न अस्तेः तिपि मीन्स तिप् इति प्रथम पुरुष एकवचन प्रत्ययः प्रथम पुरुष एकवचन प्रत्यये परे इत्यर्थः भवति तिपि इत्यस्य न अस्तेः यत् कार्यमुक्तं सूत्रे अस्तेः धातोः न भवति अस्तेः मीन्स असभूवि इति धातोः विषये न भवति तिपि परतः सकारान्तस्य पदस्य अस्ति भिन्नस्य दकारादेशो भवति इति वृत्ति so now we have to take the examples with sakaranta sakarantasya padasya we will take up pradhamam sakaranta dhatuh chakasru iti dhatuh ऋकारः अत्र इत् भवति चकास् इति धातोः निजरूपं चकास् दीप्तौ इत्यर्थः प्रकाशः इत्यर्थः अदादिगणः चकास्ति इति रूपं भवति अस्य धातोः लङ् लकारः उदाहरणम् अडागमः भवति अट् चकास् धातुः प्लस् ति इत्यस्य चपो लुक् भवति ति इत्यस्य इकारस्य लुकि कृते भवति अ चकास् अल्ज्ञादि सूत्रेण त इत्यस्य लोपः अचकास् इति रूपं भवति एतत् पदं तो पदस्य दकारः प्रकृतसूत्रेण अचकाद् अचकाद् इति रूपम् अचकाद् लङ्लकारः शोन् ब्रैट्लि इत्यर्थः अचकाद् भवान् you had shown bright इत्यर्थः भवान् इति अनुप्रयोगः वाक्ये इपः अभिव्यक्तये अर्थात् प्रथम पुरुष प्रयोगः इति सूचनार्थम् अनदर सकारान्त धातुं स्वीकुर्मः शासु अनुशिष्टौ अदादिगणः शास्ति इति रूपम् अथवा अनुपूर्वक अनुपूर्वक स्वीकुर्मः
तत् पर्याप्तं भवति। अनुपूर्वक शास् स्वीकुर्मः, तस्य लङ् रूपं स्वीकुर्मः। प्रथमपुरुष एकवचनम् अनु इति उपसर्गः अट् शास् अज्ञादिसूत्रेण तकारस्य लोपः अन्वशास् इति रूपम्। तकारस्य अन्वशास् इति पदं भवति, तकारस्य दकारादेशः अन्वशाद् अन्वशाद् भवान्। You had followed the guru, or you had instructed the guru very intelligently. Ipi iti uktam. Tasya kim prayojanam? Chakas plus quip. Quip prachayanta शब्दस्य उदाहरणं स्वीकुर्मः। क्विप् सर्वलोपि चकास् भवति। अत्र पदस्य सकारस्य चकास् इति पदं भवति, सकारस्य दकारादेशो भवति वा न भवति। किमर्थं? टिप् नास्ति, अत्र क्विप् वर्तते। टिप् नास्ति इति कृत्वा अत्र चकास् इत्यस्य सकारस्य दकारादेशो न भवति। दकारादेशो न भवति चेत् किं भवति? चकास् इत्यस्य पदत्वम् इति कृत्वा ससजसोरुः इति चकार भवति। खरवसानयोर्विसर्जनीयः इति कृत्वस्य विसर्गो भवति, चकाः इति रूपं भवति। अनस्तेः इति किमर्थम् उक्तम्? अस्ति इति धातोः सकारान्तस्य पदस्य न भवति इति उक्तम्। तस्य उदाहरणं वेदवाक्यं दीयते। आप एव इदं सलिलं सर्वमाः इति वेदमन्त्रः। सन्धिविभागं कुर्मः। आप एव इदं सलिलं सर्वम् आह इति वाक्यम्। आह इति प्रकृत उदाहरणम्। अस् धातोः, अस् धातुः प्लस् लङ् आडागमः। अजादीनाम् आड् अजादीनाम् इति आडागमः। आड् अस् चपो लुक् प्लस् त् बहुलं छन्दसि अस्ति सिचो अपृक्ते ईडागमस्य बहुलं छन्दसि इति 7397 सूत्रेण अत्र ईट् न भवति। एतद् वेदवाक्यम् इति कृत्वा तेन किं भवति? आ प्लस् अस् प्लस् त् इति स्थिते आसुत् इति भवति। अच्छा, हल्ग्यादिसूत्रेण तकारस्य लोपः आस् इति भवति फैनल् रूपं। तकारस्य दकारादेशो न भवति अत्र, बिकास् दिस् इस् अस्ति। अस्ति इति सकारान्त धातुः, न तु चिपि अनस्तेः इति उक्तत्वात्। तो दकारादेशो न भवति, आस् एव तिष्ठति। आस् इत्यस्य सकारस्य ससजसोरुः इति आर् इति भवति। रेफस्य विसर्गः आह इति रूपम्। तत् आह इति रूपम् अत्र आप एव इदं सलिलं सर्वम् आह इत्यत्र दृष्टम्। अनस्तेः इति पर्युदासः कृतः इति कृत्वा एतद् रूपं सिद्ध्यति। Now we will take up the next सूत्रम् 8 to 74. सिपि धातोर् रुर्वा इति सूत्रम्। सः दः इति अनुवर्तते, पदस्य इति अधिकृतम्। अत्र सन्धि विभागः क्रियते। सिपि, सिपि मीन्स् मध्यम पुरुष एकवचन रूपे इत्यर्थः। धातोः रुः वा। सिपि परतः सकारान्तस्य पदस्य धातोः रुः इति अयम् आदेशो भवति, दकारो वा भवति। either ru or dakarah. We will take up example. Same examples of dhatus in the last sutram can be taken,
बट विथ मध्यम पुरुष एकवचनम चकास प्लस लंग मध्यम पुरुष एकवचनम अडागमः अट् चकास प्लस स इतश्च इति सी इत्यस्य स अचकास प्लस स अल्ज्ञादिना कुलोपः अचकास अत्र सूत्र सूत्रानुसारं ऋत्वे कृते सकारस्य ऋत्वे कृते अचकार सर्वसानयोर्विसर्जनीयः इति ऋत्वस्य विसर्गः अचकाः इति रूपम् पक्षे सकारस्य दकारादेशो भवति दकारे कृते अचकाद् इति रूपं भवति तो अचकाः इति एकं रूपं ऋत्वे कृते दकारे कृते अचकाद् इति वाक्योदाहरणम् उच्यते अचकास् त्वम् अत्र विसर्जनीयस्य सः इति अचकाः विसर्गस्य सकारः अचकास् त्वम् अचकाद् त्वम् करिच इति दकारस्य तकारः अचकात् त्वम् त्वम् इति अनुप्रयोगः वाक्ये चिपः मध्यमपुरुष एकवचनस्य अभिव्यक्तये अत्र एकः विशेषः धातु इति शब्दग्रहणं किमर्थं कृतं सूत्रे यावता सकारान्तस्यापि पदस्य रेफदकारौ उच्येयाताम् न च सिपि सकारान्तात् धातोः अन्यदस्ति सिपि सकारान्तात् धातोः अन्यदस्ति इति न इत्यतः आशंका परिहारार्थम् उच्यते धातु शब्दग्रहणम् उत्तरसूत्रे पूर्वोरुपधायाः इत्यत्र तत् पदस्य ग्रहणार्थम् उत्तरसूत्रे ग्रहणार्थम् अत्र धातु इति शब्दस्य ग्रहणं कृतम् अस्मिन् सूत्रे देन् रुग्रहणं च उत्तरसूत्रे गश्च इति सूत्रे तदर्थम् एतत् ऋत्वस्य ग्रहणं कृतम् पक्षे ऋत्वं यथा स्यात् इत्येवम् अर्थम् Now we will take up the next sutram 8 to 75. Dascha kipi rurva daha iti anuvartate. Purvam we have taken sakarantasya dhatoho udaharanam sवीकृतम् अस्मिन् सूत्रे दकारान्तस्य धातोरपि एतत् कार्यं भवति इति उक्तम् दश्च इति सूत्रम् दकारान्तस्य धातोः पदस्य सिपि परतः रुर्भवति दकारो वा भवति दकारः इति पूर्वस्मात् अनुवृत्तिः दकारान्त धातु तस्मात् पदं स्वीकरणीयम् उदाहरणार्थम् विधिर्विदारणे विद् धातुः स्वीकृतः कृधादिगणः उभयपदी विनक्ति भिन्ते इति रूपद्वयं भवति विद् प्लस लङ् मध्यमपुरुष एकवचनम् अट् आगमः विद् धातुः अत्र स्न्यं भवति विनद् भवति तस्मात् मध्यमपुरुष एकवचनम् अभिनद् प्लस दकारस्य ऋत्वपक्षे अभिनर् प्लस अल्ज्ञादि सूत्रेण सुलोपः अभिनर् ऋत्वस्य विसर्गः अभिनः इति रूपम् पक्षान्तरे दकारस्य दकारपक्षे दकारादेशपक्षे अभिनद् इति रूपं भवति वाक्य निर्माणं कुर्मः अभिनः त्वम् विसर्जनीयस्य सकारः अभिनस्त्वम् अभिनद् त्वम् करिच इति दकारस्य दकारादेशः अभिनत् त्वम्
अत्रापि त्वम् इति अनुप्रयोगः मध्यमपुरुष एकवचन रूपार्थम्. Second example with dakaranta dhatu is shidir dvaidhikarane udhadi chinatti tasmat lang prathama purusha madhyama purusha ekavachanam. यथा पूर्वमेव तस्य अडागमः इत्यादिकं भवति. दकारस्य दकारादेशपक्षे अभिन्न अच्छिनत्वम् इति रूपं भवति. दकारस्य ऋत्वादेशे अभिनस्त्वम् अच्छिनस्त्वम् इति भवति. चिद धातुः अच्छिनस्त्वम् इति भवति. Then we will take up the next sutra. रोरुपधायाः दीर्घ इकः पदस्य धातोः इति अनुवर्तते. तत्र सन्धिविभागः क्रियते. ध्रुवोः मीन्स् रेफ वकारयोः संयोगः. तस्मात् षष्ठी एकवचनं. ध्रुवोः धातोः पदस्य उपधायाः इकः दीर्घो भवति. वृत्ति एवं प्रचलति. रेफ वकारान्तस्य धातोः पदस्य उपधायाः इकः दीर्घो भवति. So even though the dhatu first taken up is not रेफान्तः, यत्र रेफान्तं भवति अनन्तरकार्यै तद् स्वीक्रियते. फॉर एग्जाम्पल गृ शब्दे क्रियादिगणः परस्मैपदी गृणाति शब्दं करोति इत्यर्थः. अत्र गृ धातुः गृ प्लस् पिप् ऋकारान्त धातुः रूत इत् धातोः इति 7/100 सूत्रेण ऋकारस्य इकारो भवति आदेशः. ऋकारस्य स्थाने आगतम् इति कृत्वा पुरन् रपरः इति रपरत्वेन आगच्छति. So it becomes ru becomes ir. So gru plus quip, gir plus quip, गिर् इति रूपं भवति. तस्य प्रथमा विभक्ति एकवचन रूपं गिर् प्लस् सु. अल्ङ्यादि सूत्रेण सु इत्यस्य लोपः. गिर् प्रकृत सूत्रेण अत्र उपधायाः इकः दीर्घः भवति. अत्र उपधा इकारः. तस्य दीर्घत्वे कृते गीर् इति भवति. रेफस्य विसर्गः ईहि इति रूपं. ग्रू प्लस् पिप् इत्यस्य ईहि इति गिर् इति प्रातिपदिकं भवति. तस्य प्रथमा विभक्ति एकवचनं ईहि इति भवति. ईहि मीन्स् ए वर्ड. तस्य प्रथमा विभक्तौ रूपाणि एवं भवन्ति. ईहि गिरौ गिरः. Another refanta dhatu is taken for example. Gurvi ikaraha ittu bhavati. Gurva iti bija roopam bhavati dhatuः. Gurva himsartha. Tasmat dhatoः quip. How this quip is enjoined here? Raja bhasa गुर्वी युतोः जि प्रू यु ग्राव तुवः क्विप इति 31177 सूत्रेण एतेभ्यः धातुभ्यः क्विप भवति. दुर्व प्लस क्विप इति स्थिते रात् लोपः छोः इति सूत्रेण रात् परस्य वकारस्य लोपः भवति. तो दुर्व इति स्थिते
वकारस्य लोपे कृते धुर् भवति। दिस इज द प्रातिपदिकम। धुर् प्लस सु प्रथमा विभक्ति एकवचनम। हल्ग्यादि सूत्रेण सुलोपः। धुर् प्रकृत सूत्रेण उपधायाः इकः दीर्घः। अत्र उपधा उकारः तस्य दीर्घः धूर् इति रूपं भवति। रेफस्य विसर्गः धूः। धुर् इति प्रातिपदिकशब्दः। तस्य अर्थः भारः वेट् इत्यर्थः। तस्य प्रथमा विभक्ति एकवचन रूपं धूः इति भवति। धूः पुरौ पुरः इति त्रीणि रूपाणि प्रथमा विभक्तौ भवन्ति। अनदर एग्जांपल भ्रू पालन पूरणयोः गृहोत्यादिगणः परस्मैपदी विपर्ति इति रूपं भवति। अथवा भ्रू पूरणे सुरादि धातुः उभयपदी पारयति पारयते टू नरिश टू फिल अप इत्यर्थः। अस्मात् धातोः पिप् 31177 राजभास गुर्वी एतद् तत्रैव प्रू इति धातुरपि वर्तते। एतेन सूत्रेण पिप् प्रत्ययः। एतद् पकारः पूर्वमस्ति इति कृत्वा उद् ओस्त्य पूर्वस्य इति 7108 सूत्रेण रूत इति धातोः इति ऋकारस्य उकारो भवति। ऋकारान्तस्य धातोः ओस्त्य पूर्वस्य ऋकारान्तस्य धातोः उत्वं भवति। तो रपरत्वेन उर् भवति। So pru becomes pur. Pur plus su. Pur iti प्रातिपदिकम। प्रथमा विभक्ति एकवचने सु। हल्ग्यादि सूत्रेण सु लोपः पुर। प्रकृत सूत्रेण उपधायाः उकारस्य दीर्घः पूर्। रेफस्य विसर्गः पूः। पूरणम् इत्यर्थः। पूः पुरौ पुरः इति प्रथमा विभक्ति त्रीणि रूपाणि। Now, as another example, we will take shasu dhatuhu. Even though this is sakaranta, anantara karyaihi sakarantasya roho iti repantam bhavati tat svikurmah. We will just see how the prakriya develops. Ang purvaka shasu. शासु अनुशिष्टौ इति धातुः। अथवा we can take शशि इच्छायाम् आंग पूर्वः आत्मनेपदम् आशंसते इति रूपम्। उणादि सूत्रेण आंगः शासु इच्छायाम् इति उणादि सूत्रेण पिप् भवति। So here आशास इति आंग पूर्वक शास धातुः। तस्मात् पिप्। पिप् सर्वलोपी प्रत्ययः आशासित रूपं भवति। आशासः क्वौ उपसंख्यानम् उणादि सूत्रेण उपधायाः इत्वं भवति। तो आकारस्य इकारः आशासित शकारादनन्तर आकारस्य इकारो भवति। तो आसिस् भवति। शशि वसि घसीनां च आदेश प्रत्ययोः इण्कोः मूर्धन्यः इति 8360 सूत्रेण अत्र सकारस्य मूर्धन्यादेशः सकारः भवति। So it becomes आसिष। तस्मात् सु प्रथमा विभक्ति एकवचनं। अल्ज्ञादना सुलोपः आसिष इति रूपम्। एतावत् सिद्धवत् कृत्वा सत्वस्य असिद्धत्वात् सकारस्य ऋत्वं भवति। ससजुषोः रुः इति सूत्रेण 8266 सूत्रेण। So here आसिर् भवति। Finally it becomes आसिर्। सस्य ऋत्वे कृते रोरुपधायाः दीर्घो इकः इति प्रकृत सूत्रेण
इकारस्य दीर्घो भवति आसीर् इति। चासिति धातुः सकारान्तः, तथापि ऋत्वे प्राप्ते उदाहरणाय अर्हं भवति। अत्र ऋत्वे प्राप्ते उदाहरणाय अर्हं भवति। तो आसिर् इति इकः दीर्घे कृते आसीर् इति भवति। ऋत्वस्य विसर्गः आसीः इति रूपं भवति। आसिष् इति निजरूपे सकारस्य प्रातिपदिकस्य प्रथमा विभक्ति एकवचन रूपम् आसीः इति भवति। आसीः मीन्स् ब्लेसिंग। एते गीः धूः पूः आसीः इति उदाहरणानि यानि दत्तानि स्त्रीलिङ्गशब्दाः। एते च रेफान्तधातूनां पदभूतानाम् उदाहरणानि। वकारान्तस्य पदस्य धातोः असम्भवात् न उदाह्रियते। Then why this vakara is taken here? Vakarasya grahanam उत्तरसूत्रार्थम्। अत्र उपधाग्रहणं किमर्थं कृतम् इति पश्यामः। दुग्ध्वी धारणपोषणयोः इति सूत्रस्य भूयः लङ् तिप् गुणः रपरत्वं युहोत्यादिभ्यः स्युः निर्वचनम् उरत्तिति अत्वं भूयाम् इत्तिति इत्वम् अभिभरत् इति रूपं भवति। अल्ज्ञादिलोपेन सकारस्य लोपो भवति। अभिभर् इति रूपं भवति। रेफस्य विसर्गः अभिभः अभिभर् भवान्। अभ्यासस्य इकारस्य दीर्घः न भवति। अत्र इकः इति किमर्थम् उक्तम्? अभिभर् इति स्थिते उदाहरणे वशब्द अकारस्य न भवति दीर्घः, अकारस्य न भवति इकः इति उक्तत्वात्। धातोः इत्येव अग्नि इति अग्नि वायु इति इकारान्त उकारान्त शब्दौ। अग्निशब्दः न धातुः वैरित्यर्थः गुणादिसूत्रेण सिद्धः। वायुः अपि एवमेव। तो अग्निशब्दस्य इकारस्य वायुशब्दस्य उकारस्य च दीर्घत्वं न भवति। अग्निः वायुः इति पदं भवति। पदस्य इत्येव गिर् इति प्रातिपदिकात् प्रथमपुरुष द्विवचन रूपं गिर् प्लस् औ। अत्र गिर् इति पदं नास्ति। तस्मात् अत्र रेफस्य उपधायाः इकारस्य दीर्घो न भवति। गिरौ इति रूपं भवति। बहुत्वे कृते गिरः इति रूपं भवति। एतेन सूत्रेण अद्यतन पाठस्य समापनं क्रियते। ओम सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति।